अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। ब्रह्मसूत्रभाष्यरत्ने चतुर्थस्य अध्यायस्य चतुर्थः पादः चरमः पादः। तत्र प्रथमम् अधिकरणं सम्पद्याविर्भावाधिकरणम्। सम्पद्याविर्भावः स्वेन शब्दात् मुक्तः प्रतिज्ञानात् आत्मा प्रकरणात् इति सूत्रत्रयात्मकम् इदं सम्पद्याविर्भावाधिकरणम्। आदौ अस्य अधिकरणस्य पारायणं पूर्वत्र अर्चिरादिना मार्गेण परविद्यावतां हिरण्यगर्भ देवतास्थानातीतं पुरुषोत्तमाभिधस्य परब्रह्मणः नारायणस्य परमसुखरूपं ब्रह्मशब्दवाच्यं पदं प्राप्य निरूपितं प्रकृतिवियुक्तम् आत्मानम् अक्षरब्रह्मात्मकतया उपासीनानाम् अपुनरावृत्तिलक्षणगतिश्च निरूपिता। इह परब्रह्मप्राप्तानां स्वरूपाविर्भावादिप्रकारो निरूप्यते। अस्माच्छरीरात् समुत्थाय परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते इति परञ्ज्योतिः सर्वोत्कृष्टं प्रकाशबहुलावृतं नारायणस्वरूपं प्राप्तस्य जीवस्य उपासितुः स्वरूपाविर्भावः उच्यते। तच्च स्वरूपं तस्य तत्कालसम्भूतं पूर्वसिद्धं वा इति संशयः। न पूर्वसिद्धं किन्तु अभिनिष्पत्तिश्रवणात् देवादिस्वरूपवत् आगन्तुकमेव। सिद्धत्वे च कुतोऽस्य संसारबन्धः? अतः तदुपासनजन्यमुक्तिफलवत् आविर्भूतं स्वरूपं तु आगन्तुकमेवेति पूर्वपक्षे प्राप्ते सिद्धान्तं ब्रूमः। परब्रह्मस्वरूपं प्राप्तस्य जीवस्य अनाद्यविद्यारूपं मलतिरोहितं चैतन्यस्वरूपं पूर्वं वर्तमानमेव मलरूप आवरणापगमात् प्रकाशबहुलावृतमाविर्भवति स्वेन शब्दात् परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते इति स्वेन रूपेण इति विशेषणशब्दात् तथावगम्यते। अन्यथा हि देवादिस्वरूपवत् आगन्तुकस्यापि स्वरूपस्य आत्मरूपत्वाभावात् स्वेनेति विशेषणम् अनर्थकं स्यात्। अत्रायमाशयः भक्तानुग्रहाय परब्रह्मणो नारायणस्य प्रसादेन स्व अविद्यारूपे मले विगलिते सति शुद्धे जीवात्मन्येव परमात्मध्यानबलेन तत्समानगुणा तत्परिचर्यार्हा पार्षदरूपा भागवती तनुः कीटपेशस्कृत्स्वरूपापत्तिन्यायेन कीटपेशस्कृत्स्वरूपापत्तिन्यायेन प्रादुर्भवति। पुस्तकान्तरेपि एकवारं पश्यन्तु। न देवादितनुवदात्मनः सकाशात् भिन्नेयमुपपद्यते। अविद्यारूपमलस्य अनादित्वात् जीवस्थानादिसंसारबन्धोपपत्तिः। अतः स्वाभाविकमेवाविद्यामुक्तस्य स्वरूपं
ಪರಮಾತ್ಮಧ್ಯಾನಬಲೇನ ಚಿದಾನಂದಘನಂ ಸರ್ವಜ್ಞತ್ವವಿಶಿಷ್ಟಂ ವೈಫೈಕನಕನ ಭಾಗವತೀ ತನು ಸಂಜ್ಞಾಂ ಆವಿರ್ಭವತಿ ಕೇವಲಮಾತ್ಮನಿಷ್ಠಸ್ಯ ತು ಅಕ್ಷರತೇಜಸಿ ನಿರವಯವತ್ವೇನ ಲೀನತ್ವೇನ ಭವತಿ ಇತಿ ಪರಬ್ರಹ್ಮೋಪಾಸನಾತ್ ಅಕ್ಷರಬ್ರಹ್ಮೋಪಾಸನೆ ಕನೀಯಸ್ತ್ವಂ ಶ್ರೂಯತೆ ಸ್ಮರ್ಯತೆ ಚ ತತೋ ಭೂಯ ಇವ ತೇ ತಮೋ ಯವು ವಿದ್ಯಾಯಾಂ ರತಾಃ. ಅಸ್ಯ ಅರ್ಥಃ ತತೋನ್ಯಸ್ಯಾಂ ವಿದ್ಯಾಯಾಂ ಕೇವಲಾಕ್ಷರಾತ್ಮೋಪಾಸನಾಯಾಂ ಯೇ ರತಾಃ ತೇ ಭೂಯೋ ಬಹುತರಂ ತಮಃ ಇವ ಅಜ್ಞಾನಸದೃಶಂ ನಿರವಯವಂ ಘನತೇಜೋಮಯಂ ಬ್ರಹ್ಮ सुषुप्तिभूतम अक्षरात्मस्वरूपम वगैरह मित्रुल भाई को मालूम है, वो आते हैं तो उसको भेजता हूँ। प्रविशन्ति थी मुझे नहीं दिया है पासवर्ड। कृष्णस्यानुग्रहो यस्मिन् सतेजसि तमीक्षते केवलं तेज एवान्ये पश्यन्ति न तु तं मुने इति नैष्कर्म्यम् अपि अच्युतभाववर्जितं नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानबलं निरञ्जनम् इति सूत्रार्थवर्णनं नारायणध्यानबलेन तं सम्पद्य स्वेन रूपेण शुद्धजीवात्मतया भागवती तन्वा भक्तस्य आविर्भावो अवगम्यते कुतः स्वेन रूपेण अभिनिष्पद्यते इति शब्दात्। किञ्च मुक्तः प्रतिज्ञानात् आत्मस्वरूपमात्रस्य प्रागेव सिद्धत्वेपि मलविनिर्मुक्तस्य विद्याबलेन आनन्दाद्याविर्भावः उच्यते। एतन्त्वेवं ते भूयो अनुव्याख्यास्यामि इति प्रजापतिवाक्ये पूर्वं रूपमलप्रयुक्तस्य पश्चात् तद्विनिर्मुक्तस्य शुद्धस्य जीवात्मनः एव मुक्त इति वक्तव्यतया प्रतिज्ञानात्। किञ्च आत्मा प्रकरणात् ते भूयोऽनुव्याख्यास्यामि इति वाक्ये पूर्वप्रकृत अपहतपाप्मत्वादिगुणकः आत्मापरविद्याबलेन प्राप्तायां मुक्तावस्थायामेव इति वाक्ये पूर्वप्रकृत अपहतपाप्मत्वादिगुणकः मुक्तावस्थायामेव वक्तव्यः, न तु बद्धावस्थायाम् इति उत्तराच्चैराविर्भूतस्वरूपस्तु इत्यत्र अभिहितात् प्रकरणात् अवगम्यते। य आत्मा अपहतपाप्मा इत्यादि प्रकृत्यैव भूयोऽनुव्याख्यास्यामि इत्युक्तत्वात् परमात्मप्राप्तिबलेन प्रादुर्भूत अपहतपाप्मत्वादिगुणकः मुक्तः आत्मा परब्रह्मसमानधर्मः पार्षदः इति सिद्धम् इति सम्पद्याविर्भावाधिकरणम्। अयञ्च चतुर्थोऽध्यायः। तत्रापि फलाध्याये अन्तिमः चरमः पादः। तत्र आदिममिदमधिकरणं सम्पद्याविर्भावाधिकरणं। सम्पद्य आविर्भावः, सम्पत्तिः प्राप्तिः योगः। अतः सम्पत्तिः इत्यस्य कृते ऐश्वर्यम् इत्यपि नाम भवति। यतोहि सम्पत्तिः ऐश्वर्यमपि एकः योगः खलु। अतः सम्पद्य इत्यस्य प्राप्तिः इत्यर्थः।
यदा च सम्पद्य प्राप्य इत्यर्थः। वैफै प्राप्य यदा तिष्ठति नाम प्राप्नोति यदा परमपुरुषं परमात्मानं परब्रह्मलोकं तदानीं तत्कृते स्वकीयं स्वरूपम् आविर्भूतं भवति। नाम यद्गुणाष्टकं तत्कृते जीवस्य कृते स्वरूपरूपेण प्रोक्तं तत्स्वरूपम् आविर्भवति इत्यर्थः। तस्य आविर्भावः यावत्पर्यन्तं प्राप्तिर्न भवति, परमपुरुषस्य अवाप्तिर्न भवति, तावत्पर्यन्तं गुणाष्टक आविर्भावः न भवति। गुणाष्टकं किं तत् इति चेत् स्वकीयं रूपं, स्वस्वरूपम् इत्युक्तत्वात् स्वकीयेन रूपेण सः आविर्भूतः भवति। तत् कथमवगम्यते इति चेत् श्रुतौ एव उपपादितत्वात्। श्रुतिप्रमाणानुगुणत्वेन रूपेणैव इदं निश्चीयते। मुक्तः विरजां तीर्त्वा यदा च परमपुरुषलोकम् अधिगच्छति, परमपुरुषमवाप्नोति, तदानीं तत्कृते शुद्धस्य कृते जीवस्य कृते स्वस्वरूपस्य आविर्भावः भवति इति इदं प्रधानं श्रुत्युक्तम् अर्थतत्त्वं साधयितुमेव अस्य अधिकरणस्य आरम्भः। अस्य अधिकरणस्य तु विषयः स्पष्टः। अस्मात् शरीरात् समुत्थाय परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते। शरीरात् समुत्थाय परमपुरुषम् उपसम्पद्य प्राप्य स्वेन रूपेण अभिनिष्पद्यते। इदं तु वाक्यम् असकृत् बहुवारं पूर्वतनेषु सर्वेषु अध्यायेषु अस्माभिः वारं वारं श्रुतमपि। अतः एतद् वाक्यं श्रवणसमनन्तरमेव अस्मत्कृते बोधार्हं भवति। तादृशम् इदं वाक्यमेव अस्य अधिकरणस्य विषयः। अत्र उपपादयति भाष्यकारः पूर्वतरे पादे किमुक्तम्? अर्चिनादिमार्गेण परविद्यावतां ब्रह्मपदवाच्य परमपदप्राप्तिः। परविद्यावन्तः ये वर्तन्ते तेषां कृते अर्चिरादिना मार्गेण एव प्राप्तिः। ब्रह्मशब्दवाच्यं पदं प्राप्य भवन्ति एते। कथं? मध्ये हिरण्यगर्भादिस्थानादिकम् अतीत्य अथवा हिरण्यगर्भादिस्थानादिकं एते न प्राप्नुवन्ति। हिरण्यगर्भ त्रिलोचन इत्यादि देवतास्थानातीतम् इदं परं ब्रह्मपदं कीदृशमिति चेत् हिरण्यगर्भादिस्थानरूपं न भवति। त्रिलोचनस्य सदाशिवस्य परमपुरुषस्य स्थानं कैलासरूपमपि न भवति। त्रिलोचनरूपदेवतायाः यत् स्थानं हिरण्यगर्भस्य चतुर्मुखस्य प्रजापतेः तस्य यत् स्थानं तस्मात् अतीतम् इदं स्थानं ब्रह्मपदवाच्यं परं पदम्। कीदृशं तत्? परमसुखरूपम्। इदम् अनयोः द्वयोः स्थानं न, अपि तु
परमपुरुषाभिधस्य परब्रह्मणः नारायणस्य स्थानं महाविष्णोः नारायणस्य तस्य तत् स्थानं परब्रह्मणः स्थानं न कैलासः नापि च सत्यलोकः ताभ्यां द्वाभ्यां सर्वथा अतिरिक्तः भिन्नः अन्यः एव अयं स्थानविशेषः यश्च नारायणस्य स्थानविशेषः यश्च पुरुषोत्तमस्य नारायणस्य परब्रह्मणः स्थानविशेषः तत् स्थानमेव स्वतः ब्रह्मपदवाच्यं तत् स्थानमेव उत्कृष्टं परमसुखरूपं पदम् अन्यत्र कुत्र सर्वत्रापि सुखम् इति भवति अत्र तु परमसुखं भवति तत्तादृशमिदं रूपं स्थानम् इदं स्थानं प्राप्य लक्षणागतिश्च निरूपिता इदं स्थानं प्राप्नोति परविद्यावान् अर्चिरादिमार्गेण अतः उत्तमां गतिं प्राप्नोति या च गतिः अपुनरावृत्तिलक्षणा अतः परविद्यावताम् अर्चिरादिमार्गेण अपुनरावृत्तिलक्षणा गतिः अभिहिता निरूपिता परविद्यावान् ब्रह्मविद्यावान् 32 ब्रह्मविद्याम् उपास्य तद्वारा परमपुरुषस्य साक्षात्कारार्थं यः प्रयत्नं करोति तत्तादृशः एव परविद्यावान् तादृशानां परविद्यावतां कृते तु अपुनरावृत्तिलक्षणा गतिः निरूपिता गमनं एतादृशं प्रोक्तं यस्य गमनस्य प्रतिगमनं न भवति गच्छति चेत् गच्छति पुनर्नायाति अतः सा गतिः चरमा गतिः अपुनरावृत्तिलक्षणा गतिः सा परविद्यावतां कृते अर्चिरादिमार्गेण परविद्यावतां कृते निरूपिता न केवलं तावदेव प्रकृतिवियुक्तात्मानम् अक्षरब्रह्मात्मकतया उपासीनानां कृतेपि तदेव प्राक्तने पादे अन्तिमे अधिकरणे उपपादितम् अन्तिमे अधिकरणे कार्याधिकरणे तदेव प्रोक्तम् ये परं प्रकृतिवियुक्तम् आत्मानं कथम् आत्मानं शुद्धात्मानं कथं शुद्धात्मानम् उपासते उपासनं करोति तादृशं शुद्धात्मानमपि ब्रह्मात्मकत्वेन रूपेण उपासनं करोति परमपुरुषात्मकत्वेन रूपेण उपासनं करोति यश्च परमपुरुषः अक्षरब्रह्मशब्देनापि अभिधीयमानः अतः अक्षरब्रह्मात्मकतया उपासीनानामपि अपुनरावृत्तिलक्षणा गतिः अभिहिता अर्चिरादिमार्गेण परविद्यावतां कृते अपुनरावृत्तिलक्षणा गतिः एवमेव प्रकृतिवियुक्तशुद्धात्मानम् अक्षरब्रह्मात्मकतया यः उपासनं करोति तत्कृतेऽपि अपुनरावृत्तिलक्षणा गतिः अभिहिता निरूपिता तर्हि अत्र सम्पद्याविर्भावः कस्य कृते भवति नाम सम्पद्याविर्भावः इति चेत् सम्पद्य स्वस्वरूपस्य आविर्भावः
गुणाष्टकवैशिष्ट्याविर्भावः तत् कस्य कृते भवति इति चेत् तद्वक्ति परब्रह्मप्राप्तानां कृते स्वरूपाविर्भावादिप्रकारः ये परं ब्रह्मतत्त्वं प्राप्तवन्तः तेषां कृते अपुनरावर्तिलक्षणागतिः द्वयोः कृतेपि अस्ति इति चेत् तौ द्वावपि परमपुरुषं परं ब्रह्म साक्षात्कुर्वन्ति प्राप्नुवन्ति इत्यर्थः। यः प्रकृतिवियुक्तं शुद्धात्मानम् अक्षरब्रह्मात्मकतया उपासनं करोति परमपुरुषात्मकतया उपासनं करोति यः परविद्यावान् अर्चिरादिमार्गेण परविद्यावान् अपि भवति तौ द्वावपि परमपुरुषलोकम् अधिगच्छन्ति नाम अपुनरावृत्तिलक्षणां गतिं प्राप्नुवन्ति। अपुनरावृत्तिलक्षणां गतिं प्राप्नुवन्ति इत्येवं रूपेण उक्तत्वात् तयोः द्वयोः कृतेपि स्वस्वरूपाविर्भावः भवति। स च स्वस्वरूपाविर्भावः कथं भवति कीदृशः भवति। अतः स्वस्वरूपाविर्भावप्रकारः निरूप्यते। स्वस्वरूपाविर्भावविधा इत्यर्थः। प्रकृतिवियुक्त आत्मस्वरूपम् अक्षरब्रह्मात्मकतया उपासते एकः अर्चिरादिमार्गेणैव परविद्यावान् अभवत् परमपुरुषम् अधिगतवान्। अनयोर्मध्ये कस्य कृते कथं स्वरूपाविर्भावः भवति इति स्वरूपाविर्भावप्रकारः अत्र निरूप्यते अस्मिन् अधिकरणे। एतदधिकरणवाक्यम् अस्मात् शरीरात् समुत्थाय परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते। परमपुरुषं प्राप्य एव एषः स्वस्वरूपेण अवतिष्ठते। अत्र परञ्ज्योतिः उपसृत्य परञ्ज्योतिः श्रेष्ठज्योतिः सर्वज्येष्ठश्रोतिः सर्वेषामपेक्षया उत्कृष्टा ज्योतिः। अतः परञ्ज्योतिः सर्वोत्कृष्टं प्रकाशबहुलावृतं नारायणस्वरूपम् अत्यन्तमुत्कृष्टम् इति चेत् तत्रापि प्रकाशभूयिष्ठमेव खलु भवेत्। एतस्य नारायणस्य यावान् प्रकाशः तत्तावान् प्रकाशः जगति तले अन्यस्य कस्यापि नास्ति। यस्य कस्यापि प्रकाशो भवति चेत् तस्य भासा सर्वमिदं विभाति। परमपुरुषस्य नारायणस्य भासा एव विराजते। अत एव नारायणस्य उपासकाः परमपुरुषस्य उपासकाः तेजस्विनः भवन्ति। तस्य परमपुरुषस्य भासा अस्य मुखे राजते, अतः तेजस्विता। अतः नारायणः प्रकाशबहुलावृतः। तादृशं प्रकाशबहुलावृतं नारायणं यः प्राप्नोति तत्तादृशस्य जीवस्य कृते सः जीवः उपासिता एव। तादृशस्य जीवस्य कृते उपासितुः स्वरूपाविर्भावः उच्यते।
तादृशस्य जीवस्य स्वरूपाविर्भावः कथं भवति? तद्वक्ति अत्र। तच्च स्वरूपं तस्य तत्कालसम्भूतं पूर्वसिद्धं वा इति संशयः। स्वरूपाविर्भावः तत्कृते भवति इति चेत् सः स्वरूपाविर्भावः तदानीं भवति अथवा पूर्वमेव सिद्धम्? यतोहि स्वरूपाविर्भावः नास्ति तर्हि एतावान् प्रकाशो वा कथं स्यात्? एतावत् दूरमपि सः कथं वा आगच्छेत्? यद्यपि उपासिता, अतः एतस्य आविर्भावः, स्वरूपस्य आविर्भावः कदा भवति? तत्काले भवति वा अथवा पूर्वमेव तत्तादृशं स्वरूपाविर्भावादिकम् अभूदिति वा अवगन्तव्यम्? न पूर्वसिद्धं किन्तु अभिनिष्पत्तिश्रवणात् देवादिस्वरूपवत् आगन्तुकमेव। इदं स्वरूपं पूर्वसिद्धं तु न भवति। पूर्वसिद्धं न, अन्यथा परञ्ज्योतिरुपसम्पद्या इत्याकारकं वाक्यं व्यर्थाय भवति। यदा प्राप्नोति तदानीमेव। एतत् कथमिति चेत् देवादयः अपि जीवविशेषाः यदा च तल्लोकं प्राप्नुवन्ति तदानीं तदनुगुणत्वेन रूपेण स्वरूपादिकं शरीरादिकं व्यवहारादिकं सर्वम् अवाप्नुवन्ति। अतः स्पष्टयति अभिनिष्पत्तिश्रवणात् देवादिस्वरूपवत् इदम् आगन्तुकमेव स्वरूपम्। अभिनिष्पद्यते इत्युक्तत्वात्। कथम् इति चेत् यदा च इन्द्रपदवीं प्राप्नोति तदानीं तद्देवरूपेण भवति, यदा च बृहस्पतिपदवीं प्राप्नोति तदानीं तद्रूपेण भवति। तर्हि तत्स्वरूपस्य तदानीम् आगन्तुकत्वमेव खलु, पूर्वं नासीदित्येव खलु वक्तव्यम्। अतः पूर्वसिद्धत्वं न भवति। न इदं पूर्वसिद्धं रूपम् अपि तु आविर्भूतं स्वरूपम्, आगन्तुकमेव स्वरूपम्। यदि पूर्वमेव सिद्धं तर्हि तत्कृते संसारः एव न भवेत्। आविर्भूतस्वरूपः संसारं किमर्थं प्राप्नोति? न संसरत्येव। अतः स्पष्टयति पूर्वसिद्धत्वेः कुतोऽस्य संसारः, अतः पूर्वसिद्धं न भवति। तत्कालसम्भूतमेव इति अवगन्तव्यम्। अतः तदुपासनजन्यमुक्तिफलवत् यदा च उपासनं करोति तदानीमेव खलु तत्कृते मुक्तिः, मोक्षः फलं भवति। मुक्तिः इति चेत् एतस्मात् शरीरात् समुत्थाय, एतस्मात् शरीरात् निर्गमनमेव खलु मुक्तिः, एतल्लोकात् निर्गमनं। यथा मुक्तिरूपं फलम् आविर्भूतं भवति तद्वदेव इदं स्वरूपमपि स्वस्वरूपमपि आगन्तुकमेव। गुणाष्टकवैशिष्ट्यमपि आगन्तुकमेव इत्येवं रूपेण पूर्वपक्षे प्राप्ते सिद्धान्तं ब्रूमः। पश्यन्तु भोः, मोक्षफलं तु प्राप्तं भवति, मुक्तः एषः भवति, एतस्मात् शरीरात् निर्गच्छति। अतः
परन्तु इदं यत् स्वरूपं वर्तते तदीयं तत् पूर्वमेव आसीत्। अनाद्यविद्यावशात् आच्छन्नमभूत् मायावशात्। अतः तत्कालसम्भूतं न भवति, इदं पूर्वसिद्धमेव इति अवगन्तव्यम्। अन्यथा जीवस्य कृते इदानीं संसारः अभवत्, संसार अनन्तरं एतदीय उपासनादि अनुष्ठानादि न परमपुरुषः उपायरूपः परमपुरुषः सन्तुष्टः सन् स्वस्वरूपं प्रकाशयति, साक्षात्कारं कारयति। अतः अखण्डभगवत्परायणो भूत्वा एषः एतस्मात् शरीरात् समुत्थाय मोक्षं लोकम् अधिगच्छति। तत्र एषः एतेन स्वरूपेण आविर्भूतः भवति। केन स्वरूपेण? पूर्वं यत् स्वरूपम् आसीत् तेन स्वरूपेण। मध्ये तत् स्वरूपं कुत्र गतमासीत्? तत्रैव वर्तते, विद्यमानमेव आसीत्, परन्तु तत् आच्छन्नमासीत्। केन आच्छन्नमासीत्? अविद्यया, कर्मणा, प्रारब्धकर्मणा, अनाद्यविद्यया। सामान्य अविद्या नास्ति एषा, अनाद्यविद्या। कर्मवासनाफलेनैव एतद्भवति। अतः पूर्वं विद्यमानमेव स्वरूपम् आविर्भवति। आपाततः पश्यामः चेत् अभिनिष्पद्यते इत्येवं रूपेण उक्तत्वात्, यथा इन्द्रादिपदवीं प्राप्य ते तत्तत् स्वरूपेण आविर्भूताः भवन्ति, तद्वत् येषोऽपि आविर्भूतो भवति इत्येवं रूपेण ज्ञायते। परन्तु किञ्चिदिव तदीयं पूर्ववृत्तान्तादिकं पूर्वतनस्थित्यादिकं गत्यादिकं कीदृशमासीदित्यवगच्छामः चेत् कथमेषः एतत् प्रपञ्चम् आगतवान्, कथं एषः एतत् प्रपञ्चे संसारे भोगादिकं भुङ्क्ते, दुःखादिकं भुङ्क्ते इति चिन्तयामः चेत् तदानीं ज्ञायते अविद्यायाः सम्बन्धेनैव कर्मणः सम्बन्धेनैव प्रारब्धकर्मणाञ्च एतेषां सञ्चितादीनामपि कर्मणां बलेनैव एतादृशं भोगं भुङ्क्ते। अतः स्पष्टयति, ब्रह्मस्वरूपं प्राप्तस्य जीवस्य अनाद्यविद्यारूपमलतिरोहितं चैतन्यस्वरूपम्। इदं चैतन्यस्वरूपं मलेन तिरोहितमासीत्। तन्मलं कीदृशमिति चेत् अविद्यारूपं मलम्, अनाद्यविद्यारूपं मलम्। अनाद्यविद्यारूपं मलेन तिरोहितस्य चैतन्यस्वरूपं पूर्वं वर्तमान चैतन्यस्वरूपं पूर्वं तत् चैतन्यस्वरूपं कीदृशमिति चेत् पूर्वं वर्तमानमेव। इदानीम् आविर्भूतम् इत्येवं रूपेण न, इदानीं तत् आविर्भूतम् इत्येवं रूपेण शब्दः आयाति चेदपि तत् इदानीं प्रकाशितम् इत्यर्थः। कुतः? अविद्यायाः मायायाः निर्गतत्वात्, विनाशात्, असम्बन्धात्। इदं चैतन्यस्वरूपं पूर्वं वर्तमानमेव मलरूप आवरण अपगमात्। आवरणं गतम्, अतः प्रकाशितं भवति इत्यर्थः। यथा दर्पणस्य मलं भवति, अतः दर्शितं दृष्टं न भवति, मलम् अपगच्छति तर्हि स्वरूपम् आविर्भूतं भवति, ज्ञातं भवति, प्रकाशितं भवति। तर्हि तत् स्वरूपं कुत्र आसीत्? तत्रैव आसीत्। अतः वदति मलरूप आवरण अपगमात्
किमभूत् प्रकाशबहुलावृतम् आविर्भवति यावान् प्रकाशः तावान् प्रकाशम् उपादाय तदिदं स्वरूपम् आविर्भवति स्वेन शब्दात् तत्कृते स्पष्टरूपेण वाक्यस्यैव विद्यमानत्वात् परं ज्योतिरुपसम्पद्य स्वेन रूपेण स्वकीयेन रूपेण स्वकीयं रूपम् इति चेत् पूर्वम् अस्ति चेदेव खलु तत् स्वकीयं भवति अन्यथा स्वकीयं कथं स्यात् स्वीयं रूपं कथं स्यात् तर्हि आविर्भूतं रूपं स्यात् देवादिकं तु आविर्भूतं रूपं तत्तु स्वीयं रूपं नास्ति स्वीयं रूपं तु जीवस्वरूपं शुद्ध जीवस्वरूपम् अतः तत्र स्पष्टरूपेण स्वेन रूपेण इति स्वेन इत्याकारकस्य शब्दस्य विद्यमानत्वात् कीदृशस्य तस्य विशेषणस्य विद्यमानत्वात् इति स्पष्टयति अन्यथा स्वेन इति विशेषणम् अनर्थकं स्यात् अत्रायमाशयः भक्तानुग्राहकस्य परब्रह्मणो नारायणस्य प्रसादेन स्वाविद्यारूपे मले विगलिते परब्रह्मणः नारायणस्य प्रसादेन कृपाकटाक्षेणैव इदं मलं विगलितं भवति तदानीमेव शुद्धे जीवात्मन्येव परमात्मध्यानबलेन तत्समानगुणाः तत्परिचर्याः पार्षदरूपाः भागवती तनुः शुद्धे जीवात्मन्येव परमात्मध्यानबलेनैव एतद्भवति परमात्मनः निरन्तर अनुसन्धानबलेन भागवती तनुः आयाति का सा भागवती तनुः तत्परिचर्यार्हा भागवती तनुः अन्यथा व्याध्यादिना पीडितं भवति चेत् स्थौल्यादिना तु पीडितं भवति चेत् कैङ्कर्यादिकं सेवादिकं कर्तुं न प्रभवति अतः व्याध्यादिपीडारहितं तद्भवति अतः दिव्यं भवति फ्लेक्सिबल् भवति यद् कैङ्कर्यं कर्तुं यादृशं कैङ्कर्यं सेवादिकं कर्तुं यादृशं शरीरमपेक्षितं तत् तादृशमपि एषः अधिगन्तुमर्हति सूत्ररूपेण भूत्वा तन्तुरूपेण भूत्वा अपि भगवन्मालासेवायां स्वयं सूत्रो भूत्वापि तत्र परमपुरुषस्य सुखम् अनुभोक्तुं शक्नोति तच्छरीरे एव मालारूपेण भूत्वापि फ्लेक्सिबल् खलु तत्तत् स्वरूपम् अवाप्तुमपि शक्नोति पुष्परूपेण भूत्वा भगवन्मुखारविन्द समीपमपि गन्तुमर्हति तदेव कैङ्कर्यं तेन ईप्सितम् अतः तत्कृते सः तदनुगृह्णाति कामचारो भवति यावत् शरीरं भिन्नं भिन्नमपि अवगत्य प्राप्य कैङ्कर्यं कर्तव्यं तर्हि तावत् शरीरमपि प्राप्नोति अतः स्पष्टयति स्वेन रूपेण इति विशेषणात् तथा अवगम्यते अन्यथा इदं विशेषणम् अनर्थकं स्यात् इत्यनन्तरं वदति भगवतः नारायणस्य प्रसादेनैव स्व अविद्यारूपे मले विगलिते सति शुद्धे जीवात्मन्येव परमात्मध्यानबलेनैव तत्परिचर्य अर्ह तत्समानगुणाः परमात्मसमानगुणाः अपि चतुर्भुजरूपेणापि भवति द्विभुजरूपेणापि भवति बहुस्वरूपेणापि भवति एकस्वरूपेणापि भवति भिन्नभिन्नस्वरूपेणापि भवति भागवतीं तनुं प्राप्य भगवत्सम्बन्धिनीं तनुं प्राप्य भगवत्कैङ्कर्य अनुकूलां तां प्राप्य
भगवतः सेवां करोति, नित्यसेवां करोति। तनुः भागवती तनुः प्रादुर्भवति कथमित्येते कीटपेशकृत्स्वरूपापत्तिन्यायेन। तत् कीटरूपेणापि भवति, पेशरूपेणापि भवति, अन्यान्यरूपेणापि भवति खलु। तत् एकमेव तत् पतङ्गरूपेण भवति, कम्बलकीटरूपेण किञ्चित् दीर्घरूपेणापि भवति, अनन्तरं तदेव पतङ्गरूपेणापि भवति, तदेव कृमिरूपेणापि भूत्वा गच्छति। यथा भिन्नभिन्नशरीरादिकमपि अवाप्य एकः कीटविशेषः अत्र भूलोके अस्मत्कृते दृश्यमानः भवति, तथा एषः प्रादुर्भवति, भागवती तनुः प्रादुर्भवति। भोगार्थं न, भगवत्कैङ्कर्यार्थं, सेवार्थं। न देवादितनुवत् आत्मनः सकाशात् भिन्ना इदं शरीरम् आत्मनः सकाशात् देवादिवत् भिन्नं शरीरं नास्ति। इदं शरीरम् आत्मनः शरीरमेव, परन्तु दिव्यं शरीरम्, अनुकूलं शरीरं, फ्लेक्सिबल् शरीरं, कैङ्कर्यार्थं विद्यमानं शरीरं, स्वस्वरूपेण आविर्भूयैव एतत् कर्तुं शक्नोति सः। अन्यथा सत्यकामः सत्यसङ्कल्पः न भवति चेत् कथम् एवं रूपेण कर्तुं प्रभवति। अतः गुणाष्टकपूर्णः भवति, स्वस्वरूपेण आविर्भूतः भवति। अविद्यारूपमलस्य अनादित्वात् जीवस्थानादि संसारबन्धोपपत्तिः। अविद्यारूपमलस्य अनादित्वात्, अविद्यारूपमलम् अस्ति खलु कर्म, तदपि अनादित्वात् जीवस्थानादि संसारबन्धोपपत्तिः। अविद्यारूपकर्मणः विनाशे सति, विनिर्गमे सति मोक्षलोकापत्तिः, एतादृशदिव्यशरीर अवाप्तिः। तदानीं तदीयं तत्स्वरूपं पूर्वतनमेव आविर्भूतं भवति। अतः इदं यत् स्वरूपं वर्तते तत् परमपुरुषस्य यत् पूर्वसिद्धमेव स्वरूपं, तत्कालसम्भूतं स्वरूपं नास्ति। जीवस्य तत्कालसम्भूतं स्वरूपं नास्ति। अतः स्वाभाविकमेव अविद्यामुक्तस्य स्वरूपं परमात्मध्यानबलेन चिदानन्दघनं, स्वाभाविकमेव इदं स्वरूपं, तदीयं स्वभावरूपेण विद्यमानमेव इदं स्वरूपम् अविद्यया मुक्तः, अतः तत्स्वरूपम् आविर्भूतं भवति। कथं? परमात्मध्यानबलेनैव आविर्भूतं भवति। अत एव परमात्मनः दिव्यानुग्रहेण स्वकीयं स्वरूपं स्वस्मिन् आविर्भूतं भवेदित्येव प्रार्थनामपि कुर्वन्ति पूर्वाचार्याः सर्वे। अतः चिदानन्दघनं सर्वज्ञत्वादिविशिष्टं भागवतीतनुसंज्ञाम् आविर्भवति। सर्वज्ञत्वादिविशिष्टम् इदं शरीरं, तनुः, भागवती तनुः, भगवत्सम्बन्धी कैङ्कर्यार्थमेव विद्यमानं तनुः। अतः तत्तादृशसंज्ञां भागवतीतनुसंज्ञामेव आविर्भवति। केवल आत्मनिष्ठः अस्ति खलु, प्रकृतियुक्तम् आत्मानम् अक्षरब्रह्मात्मकतया उपासनं करोति, सोऽपि अर्चिरादिमार्गेणैव आगतवान्। सः किं करोति? केवल आत्मनिष्ठस्य तु
ಅಕ್ಷರತೇಜಸಿ ನಿರವಯವತ್ವೇನ ಲೀನತ್ವಮೇವ. ಸಹ ಅಕ್ಷರತೇಜಸಿ ನಿರವಯವತ್ವೇನ ರೂಪೇಣ ತತ್ಕೃತೆ ಸಾವಯವತ್ವಮೇವ ನಾಯಾತಿ. नाम दिव्यं शरीरमेव न आप्नोति. नाम किं भवति तत्र केवलं अक्षरतेजसि लीनो भवति. अक्षरस्य तस्य तेजसि लीनो भवति. कुतः? अवयवाभावात्. परब्रह्मोपासनात् अक्षरब्रह्मोपासने कनीयस्त्वं श्रूयते. अतः अक्षरब्रह्मोपासनं करोति खलु, प्रकृतिवियुक्त आत्मानमेव अक्षरब्रह्मात्मना उपासनं करोति. परब्रह्मात्मकतया उपासनं करोति, अक्षरब्रह्मात्मकतया उपासनं करोति. अतः एतस्मिन् अर्चिरादिमार्गे सः समायाति, परन्तु एषः तत्रैव वितिष्ठते. परब्रह्मोपासनात् अक्षरब्रह्मोपासने अतः एव कनीयस्त्वं निकृष्टत्वम् उच्यते च श्रुतौ. ततो भूयैव ते तमो यौ विद्याया गुम्रताः. ततो भूयैव तमः भवति. केषां कृते? ये परं विद्यायां रताः, ज्ञाने उपासने एव वर्तन्ते, परन्तु तेषां कृते पूर्णरूपेण तादृशविनिर्मोकः नाभूत्. परमात्मात्मकत्वेन रूपेण स्वात्मानं, नाम अक्षरब्रह्मात्मकत्वेन रूपेण स्वात्मानम् उपासनं करोति, शुद्धस्वरूपमेव उपासनं करोति, परन्तु स्वात्मानुसन्धानशीलः सः. अतः तत्रैव भवति, तस्मात् विनिर्मुक्तो न भवति, अग्रे सर्तुं न शक्नोति. अतः तद् निकृष्टं कथमिति चेत् ततो भूयैव तमः इत्युक्तम्. ये परं केवलम् आत्मोपासने एव विद्यमानाः भवन्ति, केवल आत्मनिष्ठाः इत्येवं रूपेणैव तेषां कृते उपपादनम्. आत्मानम् अक्षरब्रह्मात्मकत्वेन रूपेण उपासनं कुर्वन्ति. अतः इमे निकृष्टाः. अस्याः अर्थः ततोऽन्यस्यां विद्यायां केवलाक्षरात्मोपासनायां ये रताः, ये अन्यस्यां विद्यायां केवल अक्षरात्मोपासनायां रताः, ये विद्यायां रताः, केवल अक्षरोपासनरूपविद्यायां रताः इति तद् श्रुतिवाक्यस्य व्याख्यानं करोति. ते भूयः तमः, भूयः बहुतरं तमः, अज्ञानसदृशं तमः. निरवयवं घनतेजोमयं ब्रह्म सुषुप्तिभूतम् अक्षरात्मस्वरूपं प्रविशन्ति. घनतेजोमयं निरवयवं तत् तेजोमयं, परन्तु अज्ञान तमः इत्युक्तं, परन्तु तमः सदृशमित्यर्थः. तमः नाम अज्ञानम्. अज्ञानं गच्छन्ति इति न, अज्ञानसदृशमेव स्थानं प्राप्नुवन्ति. अज्ञानसदृशं किं तत् स्थानमिति चेत् तत् घनतेजोमयमेव ब्रह्मरूपं, परन्तु निरवयवं घनतेजोमयं तत् ब्रह्मस्वरूपं, तत् सुषुप्तिभूतं. तत् सुषुप्तौ यथा प्राप्नोति, परन्तु परमपुरुषं नाधिगच्छति, तद्वत् सुषुप्तौ यथा प्राप्नुमः खलु वयं, तद्वत् तत्सादृशमेव तत्सदृशमेव अक्षरात्मस्वरूपं प्रविशन्ति. अक्षरात्मस्वरूपमेव प्रविशन्ति, अतः अग्रे न सरन्ति. एतत् सर्वं वचनामृतादिषु अपि स्पष्टरूपेण उपपादितमपि.
ಕೃಷ್ಣಸ್ಯಾನುಗ್ರಹೋ ಯಸ್ಮಿನ್ ಸ ತೇಜಸಿ ತಮಿ ಸಮೀಕ್ಷತೆ ಕೇವಲಂ ತೇಜ ಏವಾನ್ಯೇ ಪಶ್ಯಂತಿ ತತು ನ ತು ತಂ ಮುನೇ. ವಾಸುದೇವ ಮಹಾತ್ಮೆ. ಯಸ್ಯ ಕೃತೆ ಕೃಷ್ಣಸ್ಯ ನಾರಾಯಣಸ್ಯ ಪರಮಪುರುಷಸ್ಯ ಅನುಗ್ರಹಃ ವರ್ತತೆ, ಯಸ್ಮಿನ್ ಅನುಗ್ರಹಃ ಸಹ ತೇಜಸಿ ತಂ ಈಕ್ಷತೆ, ತಂ ಕೃಷ್ಣಂ ಈಕ್ಷತೆ. ಅನ್ಯತು ಕೇವಲಂ ತೇಜ ಏವ ಈಕ್ಷಂತೆ, ತೇಜಸಿ ತಂ ನ ಈಕ್ಷಂತೆ. ಯೇ ಪರಂ ಕೇವಲಂ ಆತ್ಮಸ್ವರೂಪಮೇವ ಈಕ್ಷಂತೆ ತೇ ಅತ್ರ ಸೂರ್ಯಪ್ರಭಾಯಾಂ ಸೂರ್ಯಮಂಡಲೇ ಅಪಿ ಮಂಡಲಮೇವ ಈಕ್ಷಂತೆ, ಮಂಡಲಗತಂ ತೇಜಃ ಏವ ಈಕ್ಷಂತೆ. ಯೇ ಪರಂ ಪರಮಪುರುಷೋಪಾಸಕಾಃ ತೇ ಮಂಡಲೆ ಸವಿತೃನಾರಾಯಣಮಪಿ ತಂ ಕಿರೀಟ ಹಾರಾದಿ ದಿವ್ಯ ಮಂಗಳ ವಿಗ್ರಹಂ ಆಪ್ರನಖಾತ್ ಸರ್ವಯೇವ ಸುವರ್ಣಃ ಇತ್ಯೇವಂ ರೂಪೇಣ ವಿದ್ಯಮಾನಂ ಜಾಜ್ವಲ್ಯಮಾನಂ ಪರಮಪುರುಷಂ ಕಿರೀಟಹಾರಾದಿ ಉಪೇತಂ ತಂ ಸಾಕ್ಷಾತ್ಕುರ್ವಂತಿ. ಸವಿತೃಮಂಡಲ ಮಧ್ಯವರ್ತಿನಂ ತಂ ನಾರಾಯಣಂ ಅಧಿಗಚ್ಚಂತಿ. ಅನ್ಯ ಕೇವಲಂ ತೇಜಃ ಏವ ಈಕ್ಷಂತೆ. ಯೇ ಪರಂ ಕೃಷ್ಣಸ್ಯ ಅನುಗ್ರಹಿಣಃ ಪ್ರಾಪ್ತಾನುಗ್ರಹಾಃ ತೇ ತೇಜಸಿ ತಮೀಕ್ಷಂತೆ, ಅನ್ಯೇ ಕೇವಲಂ ತೇಜ ಏವ ಈಕ್ಷಂತೆ ನ ತು ತಂ ಪರಮಪುರುಷಂ. ಹೇ ಮುನೇ ಇತಿ ಸಂಬೋಧ್ಯ ಉಪಪಾದಯತಿ. ನೈಷ್ಕರ್ಮ್ಯಮಪಿ ಅಚ್ಯುತಭಾವವರ್ಜಿತಂ ನ ಶೋಭತೆ. ನೈಷ್ಕರ್ಮ್ಯಂ ಪ್ರಾಪ್ತಂ ಇತಿ ಸ್ಯಾತ್. ಕರ್ಮರಹಿತಃ ನಿರ್ಗತಂ ಕರ್ಮಪರಸ್ತಾತ್ ನೈಷ್ಕರ್ಮ್ಯಂ ಪ್ರಾಪ್ತಂ ಚೇದಪಿ ಅಚ್ಯುತಭಾವವರ್ಜಿತಂ ತತ್ ನೈಷ್ಕರ್ಮ್ಯಂ ಭವತಿ ಚೇತ್ ತತ್ ನ ಶೋಭತೆ. ತದಪಿ ಏಕರೀತ್ಯಾ ನಿರಂಜನಂ ಜ್ಞಾನಮಲಮೇವ. ನೈಷ್ಕರ್ಮ್ಯಂ ಪ್ರಾಪ್ನೋತಿ ಪರಂತು ಅಚ್ಯುತಭಾವः ನಾಸ್ತಿ, ಪರಮಪುರುಷಾನುಸಂಧಾನಂ ನಾಸ್ತಿ, ಅತಃ ತತ್ರ ದೋಷः ನಾಸ್ತಿ, ಪರಂತು ಜ್ಞಾನರೂಪಂ ತತ್ ಮಲಂ ಅಮಲಂ ನ ಭವತಿ. ಕುತಃ ನಿಕೃಷ್ಟಮೇವ ಸ್ಥಾನಂ ತೇನ ಪ್ರಾಪ್ನೋತಿ. ಅಕ್ಷರಬ್ರಹ್ಮಾತ್ಮೋಪಾಸೀನಃ ಸಹ ಶುದ್ಧಾತ್ಮಸ್ವರೂಪ ಅನುಸಂಧಾತ ತಮೇವ ಲೋಕಂ ಪ್ರಾಪ್ನೋತಿ, ತತೋಪ್ಯಗ್ರೆ ಮುಕ್ತಃ ನ ಭವಿತುಮರ್ಹತಿ. ಅತಃ ತತ್ಕೃತೆ ಕನೀಯಸ್ತ್ವಂ ತತ್ತೇಜಸಿ ಏವ ಲೀನೋ ಭವತಿ. ಕುತಃ ನಿರವಯವತ್ವಾತ್. ಕಿಂಚ ಮುಕ್ತಃ ಪ್ರತಿಜ್ಞಾನಾತ್ ಆತ್ಮಸ್ವರೂಪಮಾತ್ರಸ್ಯ ಪ್ರಾಗೇವ ಸಿದ್ಧತ್ವೇಪಿ ಮಲವಿನಿರ್ಮುಕ್ತಸ್ಯ ವಿದ್ಯಾಬಲೇನ ಅಪರಿಚ್ಛಿನ್ನ ಆನಂದಾದ್ಯಾವಿರ್ಭಾವಃ ಉಚ್ಯತೆ. ಮುಕ್ತಃ ಯೋ ಭವತಿ ತತ್ಕೃತೆ ಕೇವಲಂ ತತ್ತಾದೃಶ ಜ್ಞಾನರೂಪೇಣೈವ ಅವಸ್ಥಾನಂ ನ ಉಚ್ಯತೆ. ಕುತಃ ಇತಿ ಚೇತ್ ಯಃ ಮುಕ್ತಃ ಸಹ ಅಪರಿಮಿತ ಆನಂದಭಾಗ್ ಭವತಿ. ಅಪರಿಮಿತ ಆನಂದಭಾಗ್ ಭವತಿ ಇತಿ ಚೇತ್ ಸ್ವಸ್ವರೂಪೇಣ ಅಭಿನಿಷ್ಪನ್ನಃ ಭವತಿ, ಸರ್ವಜ್ಞಃ ಭವತಿ, ಸರ್ವಶಕ್ತಃ ಭವತಿ, ಪರಮಪುರುಷ ಸಾಕಾರಃ ಭವತಿ, ತದ್ಗುಣಕಃ ಭವತಿ. ಕೇವಲಂ ತದಾಧೀನ್ಯಮಸ್ತಿ ಪರಂತು ತತ್ಸದೃಶಃ ಏವ ಭವತಿ ಇತ್ಯೇತತ್ತು ಅಂಗೀಕರ್ತವ್ಯಂ. ಅನ್ಯಥಾ ಕೇವಲಂ ತೇಜೋರೂಪೇಣ ಭವತಿ ಚೇತ್ ತೇಜಸಿ ಏವ ಲೀಯತೆ, ಅನುಭೋಕ್ತುಮೇವ ನ ಪ್ರಭವತಿ. ಅತಃ ಮಲವಿನಿರ್ಮುಕ್ತಸ್ಯ ಏತಸ್ಯ ಜೀವಸ್ಯ
विद्याबलेन अपरिच्छिन्न आनन्द आविर्भावः भवति। एतं त्वेव ते भूयोऽनुव्याख्यास्यामि इति प्रजापतिवाक्ये एतम् अहम् इतोपि अग्रे भूयः अधिकरूपेण व्याख्यास्यामि। व्याख्यानमेव न, अनुव्याख्यानं करोमि, अनुसृत्य व्याख्यानं करोमि। तर्हि तदीयं रूपादिकं नास्ति चेत् तत्सर्वं वक्तव्यं किमर्थं स्यात्? तत्सर्वं वक्तुं किमर्थम् उपक्रान्तः भवेत्, उपक्रमणं कुर्यात्? जागरितात् प्रजापतिवाक्ये पूर्वं जागरिताद्यवस्थारूपमलप्रयुक्तस्य पश्चाद्विनिर्मुक्तस्य शुद्धस्य जीवात्मनः एव मुक्त इति वक्तव्यतया प्रतिज्ञानात्। जागरितावस्थायां मलप्रयुक्तः, पश्चात् तद्विनिर्मुक्तः इति चेत् जागरितावस्थायां यद्वर्तते तन्नास्ति इत्यर्थः, दोषान्मुक्तः इत्यर्थः। तत्तादृशः सः जीवात्मा तस्यैव स्वरूपम् अत्र उच्यते इति प्रतिज्ञां करोति, प्रतिज्ञानात्। किञ्च आत्मा प्रकरणात् ते भूयोऽनुव्याख्यास्यामि इति वाक्ये पूर्वप्रकृत अपहरपात्मत्वादिगुणकः आत्मा परविद्याबलेन प्राप्तायां मुक्तावस्थायामेव वक्तव्यः। ततो ते भूयोऽनुव्याख्यास्यामि। आत्मनः मुक्तस्य स्वरूपं भूयः अधिकरूपेणापि व्याख्यानं करोमि। कस्य? यः अपहरपात्मत्वादिगुणकः आत्मा, सः मुक्तावस्थां प्राप्नोति खलु? कदा प्राप्नोति? परविद्याबलेन मुक्तावस्थां प्राप्नोति। परविद्याबलेन मुक्तावस्थायां प्राप्तायामेव इदं वक्तव्यम्, आत्मा ते भूयोऽनुव्याख्यास्यामि इति। बद्धावस्थायां तु भूयोऽनुव्याख्यास्यामि इत्येवं रूपेण वक्तव्यस्य आवश्यकता एव नास्ति। यतोहि पूर्णरूपेण सः तत्र मलेन बद्धः, अतः दुःखादिकमेव अनुभुङ्क्ते कर्मबलेन। अतः उत्तराच्चेदाविर्भूत, किञ्च पूर्वं सूत्रे उत्तराच्चेदाविर्भूतस्वरूपस्तु इति सूत्रं भवति। आविर्भूतस्वरूपः भवति इति चेत् पूर्वं विद्यमानमेव खलु आविर्भूतं भवति, इदानीं नूतनरूपेण प्राप्नोति इत्येतत्तु न भवत्येव खलु इत्यपि अभिहितात् प्रकरणात् इदं स्पष्टरूपेण अवगम्यते। य आत्मा अपसपात्मा इत्यादि प्रकृत्यैव यः आत्मा पूर्वं यः आसीत् सः आत्मा, कः आत्मा? अपहरपात्मत्वादिरूपेण विद्यमानः यः आत्मा स एव इदानीं स्वेन रूपेण अभिनिष्पद्यते इति पूर्वतनमेव उपादाय अत्र उपादयति। तस्यैव प्रतिज्ञानमत्र, न तु अन्यस्य, तादृशगुणादिरहितस्य न। अतः अपहरपाप्मेत्यादि प्रकृत्यैव भूयोऽनुव्याख्यास्यामि इत्युक्तत्वात् परमात्मप्राप्तिबलेन किं भवति इति चेत् पूर्वं यदासीत् तत् प्रादुर्भूतं भवति। अतः प्रादुर्भूतापहरपात्मत्वादिगुणः एव अयं मुक्तः आत्मा, सः परब्रह्मसमानधर्मः पार्षदः। परब्रह्मसमानधर्मः सः भृत्यः, दासः, परमपुरुषस्य दासानुदासः इत्येवं रूपेण विद्यमानः इत्येव स्पष्टरूपेण ज्ञायते। अतः इदं स्वरूपं तत्कालसम्भूतं न भवति, अपि तु पूर्वसिद्धमेव स्वरूपम् अत्र आविर्भूतं भवति
इति स्थूणालिखनन्यायेन सुस्पष्टम् अस्मत् कृते ज्ञातं भवेत् इति धिया इदमधिकरणम् आरभ्य उपपादयति इत्यर्थः। यद्यपि अस्य अधिकरणस्य आवश्यकता नास्ति, यतोहि आविर्भूतस्वरूपस्तु इत्येवं रूपेण स्पष्टरूपेण सूत्रमपि अस्ति, तथापि कदाचित् अन्येषां प्रश्नादिकम् आयाति चेत् तदानीं उपपादनार्थम् अवगन्तुं स्पष्टयितुं च सामर्थ्यं भवेदिति धिया स्थूणालिखनन्यायेन इदम् अर्थतत्त्वम् अत्र स्पष्टं करोति, सुस्पष्टम् उपपादयति। सम्पद्याविर्भावस्वेन शब्दात् मुक्तः प्रतिज्ञानात् आत्मा प्रकरणात् इति सूत्रत्रयात्मकम् इदं सम्पद्याविर्भावाधिकरणं सम्पूर्णम्। जय श्री स्वामिनारायण। जय श्री